गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिविश्रीदसादनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती दीनामवित्र्यवतु श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। असाध्यसाधकस्वामिन् असाध्यं तव किं वद। रामदूतकृपां सिन्धो मत्कार्यं साधय प्रभो। अध षड्विंशः सर्गः। प्रसक्ताश्रुमुखी त्वेवं वृजन्ति जनकात्मजा अधोमुखमुखी बाला विलप्तुमुपचक्रमे। प्रसक्ताश्रुमुखीत्येवं ब्रुवन्ति जनकात्मजा अधोमुखमुखी बाला विलप्तुमुपचक्रमे। उन्मत्तेव प्रमत्तेव भ्रान्तचित्तेव शोचति उपावृत्ता किशोरीव विवेष्टन्ति महेतले। राघवस्य प्रमत्तस्य रक्षसा कामरूपिणा रावणेन प्रमद्याः मानीता क्रोशति बलात्। राक्षसी वशमापन्ना वत्स्यमाना सुदारुणं चिन्तयन्ती सुदुःखार्तां नाहं जीवितमुत्सहे न हि मे जीवितैरर्धो नैवार्धैर्न च भूषणैः न हि मे जीवितैरर्धो न वार्धैर्न च भूषणैः। वसन्त्या राक्षसी मध्ये विना रामं महारथम् अस्मसारमिदन्नूनमदवाप्य जरामरम्। हृदयं मम येनेदं न दुःखेनावसीर्यते। दिन्मामनार्यामसतीं याहं तेन विना कृता। मुहूर्तमपि रक्षामि जीवितं पापजीविता। का च मे जीविते श्रद्धा सुखे वातं प्रियं विना। भर्तारं सागरान्ताया वसुधाया प्रियं वधं विद्यतां भक्ष्यतां वापि शरीरं विसृजाम्यहं। न चाप्यहं चिरं दुःखं सयेयं प्रियवर्जिता। शरणेनापि सव्येन न स्पृशेयं निशाचरं। रावणं किं पुनरहं कामयेयं विगर्हितं। प्रत्याख्यातं न जानाति नात्मानं नात्मनः कुलं। यो नृशंसस्वभावेन मां प्रार्थयितुमिच्छति। छिन्ना भिन्ना विभक्ता वा दीप्ते वाग्नौ प्रदीपिता। रावणं नोपतिष्ठेयं किं प्रलापेन वश्चिरं। ज्ञातप्राज्ञकृतज्ञश्च सानुक्रोशश्च राघवः। सद्वृत्तो निरनुक्रोशः शङ्के मद्भाग्यसंशयात्। सद्वृत्तो निरनुक्रोशः शङ्के मद्भाग्यसंशयात्। राक्षसानां जनस्थाने सहस्राणि चतुर्दश। येनैकेन निरस्तानि समाङ्किन्नाभिपद्यते। निरुद्धा रावणेनाहमल्पवीर्येण रक्षसा। समर्थः खलु मे भर्ता रावणं हन्तुमाहवे। विरादो दण्डकारण्ये येन राक्षसपुङ्गवः। रणे रामेण निहतः समाङ्किन्नाभिपद्यते। कामं मध्ये समुद्रस्य लङ्केयं दुष्प्रदर्शना।
न तु राघवभानानां गतिरोदेह विद्यते किन्नु तत्कारणय्येन रामो दृढपराक्रमः रक्षसापहृतां भार्यामिष्टान्नाभ्यवपद्यते यहस्तां मान्न जानीते शङ्के लक्ष्मणपूर्वजः जानन्नपि हि तेजस्वी दर्शनं मर्शयिष्यति ऋतेति योऽधिगत्वा मां राघवाय निवेदयेतु रुद्रराजोऽपि सरणीं रावणेन निपातितः कृतं कर्म महत्तेन मां तदाभ्यवपद्यत तिष्ठिता रावणद्वन्द्वे वृद्धेनापि जटायुषा यदि मामिह जानीयाद्वर्तमानां स राघवः अद्य बाणैरभिक्रुद्धः कुर्याल्लोकमराक्षसं विधमेच्च पुरीं लङ्कां शोषयेच्च महोदधिं रावणस्य च नीसस्य कीर्तिर्नाम च नाशयेतु ततो निहतनादानां राक्षसीनां गृहे गृहे यदाहमेवं रुदति तदा भूयो न संशयः अन्विष्य रक्षसां लङ्कां कुर्याद् रामः स लक्ष्मणः न हि ताभ्यां रिपुर्दृष्टो मुहूर्तमपि जीवति चिताधूमाकुलपदा गुद्रमण्डलसङ्कुला अचिरेण तु लङ्केयं श्मशानसदृशी भवेत् अचिरेणैव कालेन प्राप्स्याम्येव मनोरथं दुष्प्रस्थानोऽयमाभाति सर्वेषां वो विपर्ययम् यादृशानेह दृश्यन्ते लङ्कायामशुभानि वै अचिरेण तु कालेन भविष्यति हतप्रभा नूनं लङ्का हते पापे रावणे राक्षसाधमे शोषं यास्यति दुर्दर्शा प्रमदा विधवा यथा पुण्योत्सवसमुत्था च नष्टभर्त्री स राक्षसी भविष्यति पुरी लङ्का नष्टभर्त्री यदाङ्गना नूनं राक्षसकन्यानां रुदन्तीनां गृहे गृहे श्रोष्यामि न चिरादेव दुःखार्तानामिह ध्वनिं सान्धकारा हतद्योता हतराक्षसपुङ्गवा सान्धकारहतद्योता हतराक्षसपुङ्गवा भविष्यति पुरी लङ्का निर्दग्धा रामसायकैः इति नाम सशिरो मां रामो रक्तान्तचेतनः जानीयात् वर्तमानां हि रावणस्य निवेशने अनेन तु नृशंसेन रावणेनाधर्मेण मे समयो यस्तु निर्दिष्टस्तस्य कालो यमागतः अकार्यं येन जानन्ति नैऋता पापकारिणः अधर्मात्तु महोत्पातो भविष्यति हि साम्प्रतं नैते धर्मं विजानन्ति राक्षसा पिशितासनाः ध्रुवं मां प्रातराशाद्दे राक्षसः कल्पयिष्यति साहं करिष्यामि तं विना प्रियदर्शनं रामं रक्तान्तनयनमपश्यन्ति सुदुःखिता यदि कश्चित् प्रदाता मे विषस्याद्यभये भवेदिव यदि कश्चित् प्रदाता मे विषस्याद्य भवेदिह क्षिप्रं वैवस्वतं देवं पश्येवं पतिना विना न जानाज्जीवितं रामः समां लक्ष्मणपूर्वजः जानन्तौ तौ न कुर्यातां नोर्व्यां हि मम मार्गणं नूनं ममैव शोकेन स वीरो लक्ष्मणाग्रजः देवलोकमितो यातस्त्यक्त्वा देहं महीतले धन्या देवाः गन्धर्वाः सिद्धाश्च परमर्षयः मम पश्यन्ति ये नादं रामं राजीवलोचनम् अदवा न चितस्याद्दो धर्मकामस्य धीमतः मया रामस्य राजर्षेद्भार्यया परमात्मनः दृश्यमाने भवेत् प्रीतिः सौहृदं नास्त्यपश्यतः नाशयन्ति कृतघ्नास्तु न रामो नाशयिष्यति किन्नु मे न गुणा केचित् किं वा भाग्यक्षयो मम
याहं सीदामि रामेण हीना मुख्येन भामिनीं श्रेयो मे जीवितान्मर्तुं विहीनाया महात्मनः रामदक्लिष्टचारित्राच्चोराच्चत्रुनिबर्हणात् अदवान्यस्तशस्त्रौ तौ वने मूलपलासिनौ भ्रातरौ हि नरश्रेष्ठौ संवृत्तौ वनगोचरौ अथवा राक्षसेन्द्रेण रावणेन दुरात्मना छद्मना साधितौ शूरौ भ्रातरौ रामलक्ष्मणौ साहमेवं गते काले मर्तुमिच्छामि सर्वथा न च मे विहितो मृत्युरस्मिन् दुःखेऽपि वर्तते धन्या खलु महात्मानो मुनयस्त्यक्तकिल्बिषाः यतात्मानो महाभागा येषा नस्तप्रिया प्रिये प्रियान्न सम्भवे दुःखमप्रियादधिकं भयं ताभ्यां हि ये वियुज्यन्ते नमस्तेषां महात्मनाम् साहं त्यक्ता प्रियार्ह्येन रामेण विदितात्मनां प्राणां त्यक्ष्यामि पापस्य रावणस्य गतावशं साहं त्यक्ता प्रियार्ह्येन रामेण विदितात्मनां प्राणां त्यक्ष्यामि पापस्य रावणस्य गतावशम् इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे षड्विंशः सर्गः समाप्तः। आपदामभर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्नमास्थाय दुःखक्षयकरो भव। अद सप्तविंशः सर्गः। युत्युक्ता सीतया घोरा राक्षस्य क्रोधमूर्छिताः काश्चिज्जग्मुस्तदा ज्ञातुं रावणस्य तरस्विनः युत्युक्ता सीतया घोरा राक्षसस्य क्रोधमूर्छिताः काश्चिज्जग्मुस्तदा ज्ञातुं रावणस्य तरस्विनः ततः सीतामुपागम्य राक्षस्यो घोरदर्शनाः पुनः पुरुषमेकाद्दमनर्दाद्दमदाब्रुवन् अध्येदानीं तवा नार्ये सीते पापविनिश्चये राक्षस्यो भक्षयिष्यन्ति मांसमेतद्यदा सुखं सीतान्ताभिरनार्याभिर्दृष्ट्वा सन्तर्जितान् तथा राक्षसी त्रिजटा वृद्धा शयाना वाक्यमब्रवीत् आत्मानं काददा नार्या न सीतां भक्षयिष्यधां जनकस्य सुतामिष्टां स्नुषां दशरथस्य च स्वप्नो ह्यद्य मया दृष्टो दारुणो रोमहर्षणः राक्षसानामभावाय भर्तुरस्याभवाय च एवमुक्तास्त्रिजटया राक्षस्य क्रोधमूर्छिताः सर्वा एवाब्रुवन् प्रीतास्त्रिजटान्तामिदं वचः कथयस्वत्वया दृष्टस्वप्नोऽयं कीदृशो निशीं तासां श्रुत्वा तु वचनं राक्षसीनामुखाच्युतम् उवाच वचनं काले त्रिजटा स्वप्नसंस्थितं गजदन्तमयीं दिव्यां शिबिकामन्तरक्षिकाम् युक्तां हंससहस्रेण स्वयमास्ताय राघवः शुक्लमाल्याम्बरधरो लक्ष्मणेन सह गतः स्वप्ने चाद्य मया दृष्टा सीता शुक्लाम्बरावृता सागरेण परिक्षिप्तं श्वेतं पर्वतमास्थिता रावणे सङ्गता सीता भास्करेण प्रभायता राघवश्च मया दृष्टश्चतुर्दन्तं महागजम् आरूढः शैलसङ्कासं चचार सह लक्ष्मणः ततस्तौ नरशार्दूलौ दीप्यमानौ स्वतेजसौ शुक्लमाल्याम्बरधरौ जानकीं पर्युपस्थितौ ततस्तस्य नगस्याग्रे ह्याकाशस्तस्य दन्तिनः भर्त्रा परिगृहीतस्य जानकी स्कन्दमाश्रिता भर्तुरङ्कान् समुत्पत्य कमललोचनां चन्द्रसूर्यौ मया दृष्टा पाणिना परिमूर्जतीं ततस्ताभ्यां कुमाराभ्यामास्थितः स गजोत्तमः सीताया च विशालाक्षा लङ्काया उपरि स्थितः पाण्डुरर्षभयुक्तेन रथेनाष्टयुजा स्वयं
युहोपयातः काकुः सह सीताया सह भार्यया लक्ष्मणेन सह भ्रात्रा सीताया सह वीर्यवान् आरुह्य पुष्पकं दिव्यं विमानं सूर्यसन्निभम् उत्तरां दिशमालोक्य जगाम पुरुषोत्तमः एवं स्वप्ने मया दृष्टो रामो विष्णुपराक्रमः लक्ष्मणेन सह भ्रात्रा सीतया सह राघवः न हि रामो महातेजः सोऽख्यो जेतुं सुरासुरैः राक्षसैर्वापि चान्यैर्वा स्वर्गपापजनैरिव रावणश्च मया दृष्टः क्षितौ तौलसमुक्षितः रक्तवासाप्यबन्मत्तः करवीरकृतस्रजः विमानात् पुष्पकादद्य रावणपतितो भुवि कृष्यमाणस्त्वया दृष्टो मुण्डकृष्णाम्बरः पुनः रदेन करयुक्तेन रक्तमाल्यानुलेपनः पिबं स्थैलं हसन् नृत्यन् भ्रान्तचित्ताकुलेन्द्रियः गद्दभेन ययौ शीघ्रं दक्षिणां दिशमास्थितः पुनरेव मया दृष्टो रावणो राक्षसेश्वरः पतितो वाक्षिरा भूमौ गर्जभाद्भयमोहितः सहसोत्थाय सम्भ्रान्तो भयार्तो मदविह्वलः उन्मत्त इव दिग्वासा दुर्व्याख्यं प्रलपन् बहु दुर्गन्धं दुस्सहं घोरं तिमिरं नरकोपमम् मलपङ्कं प्रविश्यासु मग्नस्तत्र स रावणः कण्ठे बद्ध्वा दशग्रीवं प्रमदा रक्तवासिनीं कालीकर्दमलिप्ताङ्गी दिशं यां प्रकर्षति एवं तत्र मया दृष्टः कुम्भकर्णो निशाचरः रावणस्य सुताः सर्वे मुण्डास्तैलसमुक्षिताः वराहेन दशग्रीवस्यं सुमारेण चेन्द्रजितो वृष्णेन कुम्भकर्णश्च प्रयता दक्षिणां दिशम् एकस्तत्र मया दृष्टः श्वेतश्चत्रो विभीषणः शुक्लमाल्याम्बरधरः शुक्लगन्धानुलेपनः शङ्खदुःखिविनिर्घोषैर्नृत्तगीतैरलङ्कृतः आरुह्य शैलसङ्काशं मेघस्तनितनिस्वनं चतुर्दन्तं गजं दिव्यमास्ते तत्र भीषणः चतुर्भिः सचिवैः सार्धं वैहाय समुपस्थितः समाजश्च मया दृष्टो गीतवादिद्रनिस्वनः पिबतां रक्तमाल्यानां रक्षसां रक्षवाससां लङ्का चेयं पुरी रम्या सवाजिरथकुञ्जरा सागरे पतिता दृष्टा भग्नगोपुरतोरणा लङ्का दृष्टा मया स्वप्ने रावणेनाभिरक्षिता दग्धा रामस्य दूतेन वानरेण रथरस्विना पीत्वा तैलं प्रणुत्ताश्च प्रहसन्त्यो महास्वनाः लङ्कायां भस्मरूक्षायां प्रविष्टा राक्षसस्त्रियः कुम्भकर्णादयश्चेमे सर्वे राक्षसपुङ्गवाः रक्तन्निवसनं गृह्य प्रविष्टा गोमयह्रदे अपगच्छत नस्यध्वं सीतामापस राघवः घातयेत् परमामर्षि सर्वैः सार्धं हि राक्षसैः प्रियां बहुमतां भार्यां वनवासमनुव्रतां भर्सितां तज्जितां वापि नानुमंस्यन्ति राघवः तदलं क्रूरवाक्यैर्वहां सान्त्वमेवाभिधीयताम् अभियाचामवैदेहीमेतद्धि मम यस्यामेवं व्यदस्वप्नो दुःखितायां प्रदुष्यते सा दुःखैर्विविधैर्मुक्ता प्रियं प्राप्नोत्यनुत्तमं भर्सितामपि चाचद्वं राक्षस्य किं विवक्षया राघवाद्दिभयं घोरं राक्षसानामुपस्थितं प्रणिपातप्रसन्ना हि मैथिली जनकात्मजा अलमेषा परित्रातुं राक्षस्यो महतो भयात् अपि चास्या विशालाक्षा न किञ्चिदुपलक्षये विरूपमपि चाङ्गे सुसूक्ष्ममपि लक्षणं
छाया वैगुण्यमात्रं तु शङ्के दुःखमुपस्थितम् अदुःखार्हामिमां देवीं वैहाय समुपस्थिताम् अर्धसिद्धिं तु वैदेह्या पश्याम्यहमुपस्थिताम् राक्षसेन्द्रविनाशं च विजयं राघवस्य च निमित्तभूतमेतत्तु श्रोतुमस्या महत्प्रियम् दृश्यते च सुरश्चक्षुः पद्मपत्रमिवायतम् ईशश्च हृषितो वास्य दक्षिणाया ह्यदक्षिणः अकस्मादेव वैदेह्या बाहुरेकप्रकम्पते करेणुहस्तप्रतिमः सव्यश्चोरुरनुत्तमः वेपमानः सूचयति राघवं पुरुषस्थितं पक्षीशचाकानिलयं पुनश्चोत्तमसात्ववादी पक्षीशचाकानिलयप्रहृष्टः पुनश्चोत्तमसात्ववादी सुस्वागतां वाचमुदीरयान पुनश्चोदयतीव हृष्टः पक्षिशचाकानिलयप्रहृष्टः पुनश्चोत्तमसात्ववादी सुस्वागतां वाचमुदीरयान पुनश्चोदयतीव हृष्टः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 27 सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कालनिर्योगे प्रमाणं हरिसत्तमाम् हनुमन्यत्नमास्थाय दुःखक्षयकरो भव। अद 28 सर्गः। सा राक्षसेन्द्रस्य वशो निशम्य तद्रावणस्य प्रियमप्रियार्ता सीता वितत्रास यदा वनान्ते सिंहाविपन्ना गजराजकन्या। सा राक्षसेन्द्रस्य वशो निशम्य तद्रावणस्य प्रियमप्रियार्ता सीता वितत्रास यदा वनान्ते सिंहाविपन्ना गजराजकन्या। सा राक्षसी मज्जगता च भीरुर्वाग्भिर्भृशं रावणतर्जिता च कान्तरमध्ये विजने विसृष्टा बालेव कन्या विललापसीता। सत्यं बतेवं प्रवदन्ति लोके नाकालमृत्युर्भवतीति सन्तः यत्राहमेवं परिवस्यमाना जीवामि किञ्चित् क्षणमप्यपुण्या। सुखाद्विहीनं बहुदुःखपूर्णमिदं तु नूनं हृदयं स्थिरं मे विशीर्यते यन्न सहस्रदाद्य वज्राहतं शृङ्गमिवाचलस्य। नैवास्ति दोषं मम नूनमत्र मद्याहमस्य प्रियदर्शनस्य भावन्न स्यास्याहमनुप्रदातुमलं द्विजोमन्तमिवाद्विजाय। नूनं ममाङ्गान्यचिरादनार्यस्यस्त्रैनिश्चेत्यसि राक्षसेन्द्रः तस्मिन्ननागच्छति लोकनादे गर्भस्थजन्तोरिव शल्यकृन्तः। दुःखं बतेदं मम दुःखिलाया मासौ शिरायाधिगमिष्यतोऽध्यौ बद्धस्य वध्यस्य तदा निशान्ते राजापराधादिव तस्करस्य। आरामः लक्ष्मणः सुमित्रे आराममातः सह मे जनन्या। येषा विपद्याम्यहमल्पभाग्या महार्णवेनौरिव मूढवाता। तरस्विनौ धारयता मृगस्य सत्त्वेन रूपं मनुजेन्द्रपुत्रौ नूनं विशस्तौ मम कारणात्तौ सिंहर्षभौ द्वाविवौ वैद्युतेन। नूनं सकालो मृगरूपधारी मामल्पभाग्यां लुलुबे तदानीं। यत्रार्हपुत्रं विससज्जमूढा रामानुजं लक्ष्मणपूर्वजं च। आरामसत्यव्रतदीर्घबाहो आपूर्णचन्द्रप्रतिमानवक्त्र। आजीवलोकस्य हतप्रियश्च वध्यान्नमां वेत्सि हि राक्षसानाम्। अनन्यदेवत्वमियं क्षमा च भूमौ च शय्या नियमश्च धर्मे। प्रतिव्रतात्वं विफलं ममेदं कृतं कृतज्ञेष्विव मानुषाणां। मोघो हि धर्मश्चरितो मयायं तदैकपत्नीत्वमिदं निरर्धम्।
या त्वान्न पश्यामि कृशा विवर्णा हीना त्वया सङ्गमने निराशा पितुर्निदेशं नियमेन कृत्वा वनानिवृत्तश्चरितव्रतश्च श्रीविस्तु मन्ये विपुले क्षणाभिस्त्वं रंस्यसे वीतभयकृतार्धः अहं तु राम त्वयि जातकाम चिरं विनाशय निबद्धभावा मोगं चरित्वा तपोव्रतं च त्यक्ष्यामि दिग्जीवितमल्पभाग्य सा जीवितं क्षिप्रमहं त्यजेयं विषेण शस्त्रेण सितेन वापि विषस्य दाता न हि मेऽस्ति कश्चित् शस्त्रस्य वा वेस्मनि राक्षसस्य इतीव देवी बहुधा विलप्य सर्वात्मना राममनुस्मरन्ति प्रवेपमाना परिशुष्कवक्त्रा नगोत्तमं पुष्पितमाससादा सोऽसागितं शोकाभितप्ता बहुधा विचिन्त्य सीतादवेण्युद्ग्रदनं गृहीत्वा उद्दद्य वेण्युद्ग्रदनेन शीघ्रमहं गमिष्यामि यमस्य मूलम् उपस्थिता सा मृदुसर्वगात्रा शाखां गृहीत्वा दनगस्य तस्यास्तु रामं प्रविचिन्तयन्त्या रामानुजं स्वं च कुलं शुभाङ्ग्याः शोकानिमित्तानि तदा बहूनि धैर्यार्जितानि प्रवराणि लोके प्रादुर्निमित्तानि तदा बभूः पुरापि सिद्धान्युपलक्षितानि शोकानिमित्तानि तदा बहूनि शोकानिमित्तानि तदा बहूनि धैर्यार्जितानि प्रवराणि लोके प्रादुर्निमित्तानि तदा बभूः पुरापि सिद्धान्युपलक्षितानि। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 28 सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् अनुमन्यत्नमास्ताय दुःखक्षयकरो भवाम्। अद 29 सर्गः। तदा गतान्तां विदितामनिन्दितां व्यपेतहर्षां परिदीनमानसां शुभान्निमित्तानि शुभानि वेजिरे नरं श्रिया जुष्टमिवोपजीविनः। तदा गतान्तां विदितामनिन्दितां व्यपेतहर्षां परिदीनमानसां शुभान्निमित्तानि शुभानि वेजिरे नरं श्रिया जुष्टमिवोपजीविनः। तस्या शुभं वाममरालपक्ष्मराजीवृतं कृष्णविशालशुक्लं प्रास्पन्दतैकं नयनं सुकेस्या मीनाहतं पद्ममिवाविताम्रं भुजश्च चार्वं शितपीनवृत्तपराद्यकाला गुरुचन्दनार्हः भुजश्च चार्यं चितपीनवृत्तपराद्यकाला गुरुचन्दनार्हः अनुत्तमेन द्विषितप्रियेण चिरेण वामः समवेपतासु गजेन्द्रहस्तप्रतिमश्च पीनस्तयोर्द्वयोः संहतयोः सुजातः प्रस्पन्दमानः पुरुरूरस्य रामं पुरास्तस्थितमाचचक्रे सुमं पुनर्हेमसमानवर्णमीषद्रजोद्वस्तमिवामलक्ष्याहं वासस्थिताया शिखराग्रदन्त्या किञ्चित्परिश्रं सतचारुगात्र्याहं एतैर्निमितैरपरैश्च शुभ्रूः सम्बोधिता प्रागपि साधुसिद्धैः वातातपक्लान्तमिव प्रनष्टं वर्षेण बीजं प्रतिसञ्जहर्ष तस्या पुनर्बिम्बफलादरोष्टं स्वक्षिभ्रुकेशान्तमरालपक्ष्मा वक्त्रं पभासे सितशुक्लदंष्टं राहोर्मुखाच्चन्द्र इव प्रमुक्तः सावीतशोकाव्यपनीततन्द्री शान्तञ्ज्वरा हर्षविवृद्धसत्त्वा अशोभतार्या वदनेन शुक्ले सीतां सुनारात्रिरिवोदितेन सावीतशोकाव्यपनीततन्द्री शान्तज्वरा हर्षविवृद्धसत्त्वा अशोभतार्या वदनेन शुक्ले सीतां सुनारात्रिरिवोदितेन। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे
एकोनत्रिंशः सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। अदत्रिंशः सर्गः हनुमानपि विश्रान्तः सर्वं शुश्रावतत्त्वतः सीतायास्त्रिजटायाश्च राक्षसीनाञ्च तज्जनम् हनुमानपि विश्रान्तः सर्वं शुश्रावतत्त्वतः सीतायास्त्रिजटायाश्च राक्षसीनाञ्च तज्जनम् अवेक्षमानस्तां देवीं देवतामिव नन्दनीं ततो बहुविधां चिन्तां चिन्तयामास वानरः। यां कपीनां सहस्राणि सुबहून् ययुतानि च दिक्षु सर्वासु मार्गन्ते सेयमासादिता मया चारेण तु सुयुक्तेन शत्रो शक्तिमवेक्षत चारेण तु सुयुक्तेन शत्रो शक्तिमवेक्षत गूढेन चरता तावदवेक्षितमिदं मया दवेक्षितमिदं मया गूढेन चरता तावदवेक्षितमिदं इदं मया राक्षसानां विशेषश्च पुरी चेयमवेक्षिता राक्षसाधिपतेरस्य प्रभावो रावणस्य च युक्तं तस्या प्रमेयस्य सर्वसत्त्वदयावतः समाश्वासयितुं भार्यां पतिदर्शनकाङ्क्षिणीम् अहमाश्वासयान्येनां पूर्णचन्द्रनिबाननाम् अदुष्टदुःखां दुःखात्तां दुःखस्यान्तमगच्छतीं यद्यप्यहमिवां देवीं शोकोप अतचेतनाम् अनाश्वास्य गमिष्यामि दोषवद्गमनं भवेत् गते हि मयि तत्रेयं राजपुत्री यशस्विनीं परित्राणमविन्दन्ति जानकी जीवितं त्यजेत् मया च स महाबाहुः पूर्णचन्द्रनिवारणः समाश्वासयितुं न्याय्यः सीतादर्शनलालसः निशाचरीणां प्रत्यक्षमनर्हं चापि भाषणं कदन्नु कलकर्तव्यमिदं कृच्छ्रगतो ह्यहम् अनेन रात्रिशेषेण यदि नाश्वास्यते मया सर्वदा नास्ति सन्देहः परित्यक्ष्यति जीवितं रामश्च यदि पृच्छेन्मां किं मां सीता ब्रवीद्वचः किमहं तं प्रतिब्रूयामसम्भाष्य समध्यमाम् सीता सन्देशरहितं मामितस्त्वरया गतं निर्देहदपि काकुत्सः क्रुद्धस्तीव्रेण चक्षुषा यदि चोद्योजयिष्यामि भर्तारं रामकारणात् व्यर्थमागमनं तस्य ससैन्यस्य भविष्यति अन्तरं त्यहमासाद्य राक्षसीनामिह स्थितः शयनैराश्वासयिष्यामि सन्तापबहुलाभिमाम् अहं त्वतितनुश्चैव वानरश्च विशेषतः वाचं चोदाहरिष्यामि मानुषीमिह संस्कृतां यदि वाचं प्रदस्यामि द्विजातिरिव संस्कृतां रावणं मन्यमाना मां सीता भीता भविष्यति वानरस्य विशेषेण कथं स्यादभिभाषणम् अवश्यमेव वक्तव्यं मानुषं वाक्यमर्धवतु मया सान्त्वयितुं शक्या नान्यदेयमनिन्दिता सेयमालोक्य मे रूपं जानकी भाषितं तथा रक्षोभिस्त्रासिता पूर्वं भयस्त्रासं गमिष्यति ततो जातपरित्रासा शब्दं कुर्यान्मनस्विनीं जानमाना विशालाक्षी रावणं कामरूपिणं सीतया च कृते शब्दे सहसा राक्षसीगणः नानाप्रहरणो घोरः समेयादन्तकोपमः ततो मां सम्परिक्षिप्य सर्वतो विकृताननाः वदे च ग्रहणे चैव कुर्युर्यत्नं यदा बलं
गृह्यशाखा प्रशाखाश्च स्कन्दां चोत्तमशाकिनां दृष्ट्वा विपरिदावन्तं भवेयुर्भयशङ्कितः मम रूपं च सम्प्रेक्ष्य वने विचरतो महत् राक्षस्यो भयवित्रस्ता भवेयुर्विकृताननाः ततः कुर्युः समाह्वानं राक्षस्यो रक्षसामपि राक्षसेन्द्रनियुक्तानां राक्षसेन्द्रनिवेशने ते शूलशक्तिनिस्त्रिंश विविधायुधपानयः आपतेयुर्विमर्देऽस्मिन् वेगेनोद्विग्नकारिणः संवृद्धस्तैः सुपरितो विधमन् रक्षसां बलं शक्नुयान्न तु सम्प्राप्तुं परं पारं महोदधेः मां वा गृह्णीयुराप्लुत्य बहवः शीघ्रकारिणः स्वादियं च गृहीताद्दा मम च ग्रहणं भवेत् हिंसाभिरुचयो हिंसुरिमां वा जनकात्मजां विपन्नं स्यात् ततः कार्यं रामसुग्रीवयोरिदम् उद्देशे नष्टमार्गेऽस्मिन् राक्षसैः परिवारिते सागरेण परिक्षिप्ते गुप्ते वसति जानकी विशस्ते वा गृहीते वा रक्षोभिर्मयुषयुगे नान्यं पश्यामि रामस्य साहाय्यं कार्यसाधने विमृशंश्च न पश्यामि यो हते मयि वानरः शतयोजनविस्तीर्णं लङ्घयेतमहोदधिं कामं हन्तुं समर्थोऽस्मि सहस्राण्यपि रक्षसां न तु शक्ष्यामि सम्प्राप्तुं परं पारं महोदधेः असत्यानि च युद्धानि संशयो मे न रोचते कश्च निःसंशयं कार्यं कुर्यात् प्राज्ञः ससंशयम् प्राणत्यागश्च वैदेह्या भवेदन विभाषणे एष दोषो महान् हि स्यान्मम सीताभिभाषणे भूताच्चाद्दा विनश्यन्ति देशकालविरोधिताः विक्लवं दूतमासाद्य तमः सूर्योदये यथा अद्दानद्दान्तरे बुद्धिर्निश्चितापि न शोभते घातयन्ति कार्याणि धूता पण्डितमानिनः न विनश्येत् कथं कार्यं वैक्लव्यं न कथं भवेत् लङ्घनं च समुद्रस्य कदन्नु न वृथा भवेत् कदन्नु खलु वाक्यं मे शृणुयान्नोद्विजेतव इति संचित्य हनुमां चकारमतिमान्मतिं राममक्लिष्टकर्माणं स्वबन्धुमनुकीर्तयन् नैनामुद्वेजयिष्यामि तद्बन्धुगतमानसां इक्ष्वाकूणां वरिष्ठस्य रामस्य विदितात्मनः शुभानि धर्मयुक्तानि वचनानि समर्पयन् श्रावयिष्यामि सर्वाणि मधुरां प्रब्रुवन् गिरिं श्रद्धास्यति यदा हीयं तदा सर्वं समाददे इति स बहुमिदं महानुभावो जगतिपते प्रमदामवेक्षमाणः मधुरमविदतं जगादवाक्यं द्रुमविटपान्तरमास्थितो हनुमान् इति स बहुविधं महानुभावो जगतिपते प्रमदामवेक्षमाणः मधुरमविदितं जगादवाक्यं द्रुमविटपान्तरमास्थितो हनुमान् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 30 सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। अध 31 सर्गः। एवं बहुविधां चिन्तां चिन्तयित्वा महाकपिः संस्रवे मधुरां वाक्यं वैदेह्या व्याजहारः
एवं बहुविधां चिन्तां चिन्तयित्वा महाकपिः संस्रवे मधुरं वाक्यं वैदेह्या व्याजहारः राजदशरथो नाम रथकुञ्जरवाजिमान् पुण्यशीलो महाकीर्तिरुजुरासीन्महायशः राजर्षीणां गुणश्रेष्ठतपसा शीर्षभिः समः चक्रवर्तिकुले जातः पुरन्दरसमो बले अहिंसारतिरक्षुद्रो गृणी सत्यपराक्रमः मुख्यश्चेक्ष्वाकुवंशस्य लक्ष्मीवान् लक्ष्मीवर्धनः पार्थिवव्यं जनैर्युक्तः पृथिश्रीपार्थिवर्षभः पृथिव्यां चतुरन्तायां विश्चतः सुखदः सुखीं तस्य पुत्रप्रियो ज्येष्ठताराधिपनिपाननः रामो नाम विशेषज्ञः श्रेष्ठः सर्वधनुष्मतां रक्षिता स्वस्य वृत्तस्य स्वजनस्य च रक्षिता जीवलोकस्य धर्मस्य च परं तपः तस्य सत्याभिसन्धस्य वृद्धस्य वचनात् पितुः सभार्यः सह च भ्रात्रा वीरप्रव्राजितो वनं तेन तत्र महारण्ये मृगयां परिधावतां राक्षसा निहता शूरा बहवः कामरूपिणः जनस्थानवदं श्रुत्वा हतौ च करदूषणौ ततस्त्वमर्षापहृता जानकी रावणेन तु वञ्चयित्वा वने रामं मृगरूपेण मायया समार्गमानस्तां देवीं रामः सीतामनिन्दिताम् आससादवने मित्रं सुग्रीवं नाम वानरं ततः सवालिनं हत्वा रामः परपुरञ्जयुः प्रायच्छत्कपिराज्यं तत्सुग्रीवाय महाबलः सुग्रीवेनापि सन्दिष्टा हरयः कामरूपिणः दिक्षु सर्वासु तां देवीं विचिन्वन्ति सहस्रशः अहं सम्पाति वचनाच्चतयोजनमायतम् अस्या हेतोर्विशालाक्ष्या सागरं वेगवान् प्लुतः यदा रूपं यदा वर्णां यदा लक्ष्मीं च निश्चिताम् अस्रौषं राघवस्याहं सेयमासादिता मया विररामैव मुक्त्वासौ वाचं वानरपुङ्गवः जानकी चापि तत्रुत्वा विस्मयं परमं गता ततः सा वक्रकेशान्ता सुकेशी केशसंवृतम् उन्नम्यवदनं भीरुः संसुपा वृक्षमैक्षतः निशम्य सीतावचनं कपेश्च दिशश्च सर्वा प्रदिशश्च वीक्ष्य स्वयं प्रहर्षं परमं जगाम सर्वात्मना राममनुस्मरन्तीं सा तिर्यगोर्ध्वं च ददाप्यदस्ता निरीक्षमाणा त्वमचिन्त्य बुद्धिं ददर्श पिङ्गाधिपतेरमात्यं वाताद्वयं सूर्यमिवोदयस्तम् ददर्श पिङ्गाधिपतेरमात्यं वातात्मजं सूर्यमिवोदयस्तं सा तिर्यगोर्ध्वं च ददाप्यदस्तान्निरीक्षमाणा तमचिन्त्य बुद्धिं ददर्श पिङ्गाधिपतेरमात्यं वातात्मजं सूर्यमिवोदयस्तम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 31 सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् अनुमन्यत्नमास्थाय दुःखक्षयकरो भव। अदद्वात्रिंशः सर्गः ततः शाकान्तरे लीनं दृष्ट्वा चलितमानस वेष्टितार्जुनवस्त्रन्तं विद्युत्सङ्गातपिङ्गलं ततः शाकान्तरे लीनं दृष्ट्वा चलितमानस वेष्टितार्जुनवस्त्रन्तं विद्युत्सङ्गातपिङ्गलं सा ददर्श कपिं तत्र प्रसृतं प्रियवादिनं
उल्लाकोशात्कराभासं तप्तचामीकरे क्षणम् मैथिली चिन्तयामास विस्मयं परमं गता अहो भीममिदं रूपं वानरस्य दुरासदं दुर्निरीक्षमिति ज्ञात्वा पुनरेव मुमोहस विललापवृशं सीता करुणं भयमोहिता राम रामेति दुःखार्ता लक्ष्मणेति च भामिनी रुरोध बहुधा सीता मन्दं मन्दस्वरा सती सा तं दृष्ट्वा हरिश्रेष्ठं विनीतवधुपस्थितं मैथिली चिन्तयामास स्वप्नोऽयमिति भामिनीं सा वीक्षमाणा बुधुभग्नवक्त्रं शाकामृगेन्द्रस्य यदोक्तकारं ददर्श पिङ्गाधिपतेरमात्यं वातात्मजं बुद्धिमतां वरिष्ठं सा तं समीक्षैव वृशं विसज्ञा गतासु कल्पेन बभूव सीता चिरेदसंज्ञां प्रतिलभ्य भूयो विचिन्तयामास विशालनेत्रा स्वप्ने मयायं विकृतोऽद्य दृष्टः शाकामृगशास्त्रगणैर्निषिद्धः स्वस्त्यस्तु रामाय सुलक्षणाय तदापि तिर्मे जनकस्य राज्ञः स्वप्नोऽसि नायन्न हि मे स्त्रिनिद्रा शोकेन दुःखेन च पीडितायाहं सुखं हि मे नास्ति यतोऽस्मि हीना तेनेन्दुपूर्णप्रतिमाननेन रामेति सदैव बुद्ध्या विचिन्त्य वाचा ब्रवती तमेव तस्यानुरूपाञ्च कदां तमर्धमेवं प्रपश्यामि तदा शृणोमि अहं हि तस्याद्य मनोभवेन सम्पीडिता तद्गत सर्वभावा विचिन्तयन्ती सततं तमेव तदैव पश्यामि तदा शृणोमि मनोरथस्यादिति चिन्तयामि तदापि बुद्ध्या च वितर्कयामि किं कारणं तस्य हि नास्ति रूपं सुव्यक्तरूपश्च वदत्ययं माम् नमोऽस्तु वाचस्पतये सवज्रिणीं नमोऽस्तु वाचस्पतये सवज्रिणे स्वयंभुवे चैव हुताशनाय च अनेन चोक्तं यदिदं ममाग्रतो वनौकसा तच्च तदस्तु नान्यथा नमोऽस्तु वाचस्पतये सवज्रिणीं नमोऽस्तु वाचस्पतये सवर्जिने स्वयंभुवे चैव हुताशनाय च अनेन चोक्तं यदिदं ममाग्रतो वनौकसा तच्च तदास्तु नान्यथा इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 32 सर्गः समाप्तः। आपदामपहत्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। यदक्षरं पदभ्रष्टं मात्राहीनं च तद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तमः। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यः सकलं परस्मै नारायणायेति समर्पयामि। श्रीमन्नारायणायेति समर्पयामि। सर्वं श्रीकृष्णार्पणमस्तु। श्रीरघुनन्दन परब्रह्मणे नमः। ॐ शान्तिः शान्तिः शान्तिः।